इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। राष्ट्रपति द्रौपदी मुर्मू अद्य आरभ्य ओडिशा राज्यस्य चतुर्दिवसीय यात्रां करिष्यति। संसदः वित्त संकल्पना सत्रस्य आरम्भः अस्य मासस्य 22 दिनाङ्कात् भविष्यति। सर्वकारः अग्रिमेषु 5 वर्षेषु प्रायः 2 लक्षं यावत् ग्राम पंचायतेषु बहुउद्देशीय प्राथमिक कृषि ऋण समिति पैक्स इत्यस्य स्थापनां करिष्यति। ईरानस्य परिष्कारवादी प्रत्याशिना मसूद पेजेशकियानेन राष्ट्रपति निर्वाचनं विजितम्। अपि च भारतीय बैडमिंटन क्रीडकः प्रियांशु राजावतः एंडर्स एंटोनसेन इत्येतं कनाडा ओपन बैडमिंटन प्रतिस्पर्धायाः प्रागुपान्त्यचक्रीय क्रीडायां पराजित्य उपान्त्यचक्रीय द्वन्द्वे प्रविष्टवान्। अथ वार्ताः विस्तरेण। राष्ट्रपति द्रौपदी मुर्मू अद्य आरभ्य ओडिशा राज्यस्य चतुर्दिवसीय यात्रायां भविष्यति। राष्ट्रपति अद्य सायं भुवनेश्वरे उत्कलमणि पंडित गोपबन्धु दासस्य 96तमे पुण्यतिथि समारोहे आयोजिते कार्यक्रमे भागं भजिष्यति। श्वः राष्ट्रपति मुर्मू भगवान् जगन्नाथ, बलभद्र, देवी सुभद्रा, भगवतः सुदर्शनस्य च विश्वप्रसिद्धा रथयात्रायाः साक्षी भविष्यति, यत् श्वः पवित्र तटीयपुरी नगरे भविष्यति। स्वीय यात्रावधौ राष्ट्रपतिः सोमवासरे भुवनेश्वरस्थस्य उदयगिरी खंडगिरी गुहयोः यात्रां करिष्यति। विभूति कानूनगो कलाशिल्प महाविद्यालयस्य उत्कल संस्कृति विश्वविद्यालयस्य च छात्रैः सह संवादं करिष्यति। भुवनेश्वर समीपे हरिदमदा ग्रामे ब्रह्मकुमार्याः दिव्य निवृत्ति केन्द्रस्य उद्घाटनं तस्मिन्नेव दिने स्थिरतायै जीवनशैली इति अभियानस्य आरम्भं करिष्यति। राष्ट्रपति दिल्लीं प्रत्यागमनात् पूर्वं मंगलवासरे भुवनेश्वर नगरे राष्ट्रीय विज्ञान शिक्षा अनुसंधान संस्थायाः NISER इत्यस्य 13तमे स्नातक समारोहे भागं भजिष्यति। संसदः वित्त संकल्पना सत्रस्य आरम्भः अस्य मासस्य 22 दिनाङ्कात् भविष्यति। संसदीय कार्याणां मन्त्री किरेन रिजिजुः एकस्मिन् सामाजिकान्तर्जालीय सन्देशमाध्यमेन सूचितवान् यत् सत्रम् अगस्त मासस्य 12 दिनाङ्कपर्यन्तं निरन्तरं भविष्यति। सः अवदत् 24,2025-2026 तमवर्षस्य केन्द्रीय वित्त संकल्पना पत्रं जुलाई 23 दिनाङ्के लोकसभायां प्रस्तुतं भविष्यति। श्री रिजिजुः अवदत् यत् राष्ट्रपतिः द्रौपदी मुर्मू भारत सर्वकारस्य अनुशंसया वित्त संकल्पना सत्राय संसदः द्वयोः सदनयोः आह्वानस्य प्रस्तावस्य अनुमोदनं कृतवती। गृहमन्त्रिणा अमित शाहेनोक्तं यत् सर्वकारः अग्रिमेषु 5 वर्षेषु प्रायः 2 लक्षं यावत् ग्राम पंचायतेषु बहुउद्देशीय प्राथमिक कृषि ऋण समिति पैक्स इत्यस्य स्थापनां करिष्यति। पैक्स इत्येषां स्थापना तेषु ग्राम पंचायतेषु भविष्यति ये अधुना यावत् सहकारिता क्षेत्रात् बहिः सन्ति। श्री शाहेन 2001तमे अन्ताराष्ट्रिय सहकारिता दिवसावसरे गांधीनगरस्य महात्मा मन्दिरे आयोजिते सहकारेण समृद्धि इति कार्यक्रमावधौ घोषणैषा कृता। सहकारी क्षेत्रस्य सशक्तीकरणाय केन्द्रीय सर्वकारस्य विभिन्नानां योजनानां विषये प्रवदता श्री शाहेन समितीनां व्यावहारिककरणाय सहकारी संजालस्य विस्तारे बलं प्रदत्तम्। अस्मिन् अवसरे गृहमन्त्री अमित शाह नैनो यूरिया इत्युर्वरकस्य क्रयणे कृषकाणां कृते गुजरात सर्वकारस्य विशिष्ट साहाय्योजनायाः शुभारम्भं कृतवान्। श्री शाहेन दिल्ल्याम् अमूल इत्यस्य प्रथमं जैविक भण्डारस्य आभासीय माध्यमेन उद्घाटनं विहितम्। कार्यक्रमावधौ राष्ट्रीय सहकारी जैविक समित्याः भारत जैविक गोधूम चूर्णस्यापि शुभारम्भो अभवत्। प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तंत्रांशे अपि उपलब्धो भविष्यति।
ईरानस्य परिष्कारवादी प्रत्याशिना मसूद पेजेशकियानेन राष्ट्रपतिनिर्वाचनं विजितम्। तेन अतिरूढ़िवादी सईद जलीली इत्येषः पराजितः। पेजेशकियान इत्येषः हृदयशल्यचिकित्सकः अपि वर्तते। ईरान देशे जून मासस्य 28 दिनाङ्के निर्वाचनम् अभवत्, यत्र पेजेशकियानेन 42.6% मतदानानि सम्प्राप्तानि। अपरत्र जलीली इत्यमुना 38.8% मतदानानि सम्प्राप्तानि। तमिलनाडु राज्यस्य मुख्यमन्त्रिणा एम.के. स्टालिनेन बहुजन समाजवादी पार्टीति दलस्य राज्यप्रमुखस्य के. आर्मस्ट्रांग इत्यस्य हनन प्रकरणे दोषिणाम् अन्वेषणार्थम् आरक्षकाधिकारिणः आदिष्टाः। श्री स्टालिनेन शोकसन्तप्त परिवाराय दलकार्यकर्तृभ्यश्च स्वीय संवेदना प्रकटीकुर्वता कथितं यत् ह्यः कासुचिदेव होरासु आरक्षकदलेन अस्मिन् प्रकरणे 8 जनाः निगडिताः। ह्यः सायं के. आर्मस्ट्रांग इत्यस्य हत्या चेन्नई नगरस्य पेरम्बूरस्थाने अभवत्। चेन्नई चिकित्सालये शवपरीक्षणानन्तरम् अथ पार्थिवशरीरस्य तस्य परिजनेभ्यः प्रदास्यते। अत्रान्तरे बसपा दलस्य कार्यकर्तृणः सीबीआई अन्वेषण याचनाम् अधिकृत्य चिकित्सालयात् बहिः एकत्रिताः समभवन्। बसपा दलस्य प्रमुखा मायावती श्वः चेन्नई नगरे तमिलनाडु बसपा प्रमुखस्य पार्थिवदेहाय श्रद्धाञ्जलिं समर्पयिष्यति। सुश्री मायावती सामाजिकान्तर्जालिक सन्देशे प्रोक्तवती यत् हननमिदम् अतीव निन्दनीयं वर्तते। सहैव सा दोषिभ्यः दण्डस्यापि याचनां विहितवती। असम राज्ये जलाप्लवेन सामान्य जनजीवनम् अस्तव्यस्तः समाजायत। 30 जनपदेषु 24 लक्षाधिकाः जनाः जलाप्लवेन संत्रस्ताः सन्ति। यद्यपि विगतासु 24 होरासु कस्यचिदपि मृत्युसूचना नैवोपलब्धा। अनवरततया वृष्टिकारणात् गुवाहाटी नगरे केषुचित् जलावरोधः सञ्जातः। अस्मात् कारणात् वाहनानां गमनागमनम् अपि प्रभावितमस्ति। भारतीय ऋतुविज्ञान विभागेन असमस्य प्रोन्नतस्थानेषु अतिवृष्टेः भविष्यवाणी विहिता। अस्माकं संवाददात्रा विज्ञापितं यत् काजीरंगा राष्ट्रियोद्यान प्राधिकरणेन एतावता 100 वन्यप्राणिनः संरक्षिताः। जलाप्लवेन 90 जन्तवः मृताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी सोमवासरे रूस देशस्य आधिकारिक यात्रां करिष्यति। स्वीय यात्रावधौ श्री मोदी रूस देशस्य प्रधानमन्त्रिणा व्लादिमीर पुतिन इत्यमुना सह 22तमे भारत रूस वार्षिक शिखर सम्मेलने भागं भजिष्यति। विदेश सचिवेन विनय मोहन क्वात्रा इत्यमुना ह्यः नवदिल्ल्यां वार्ताहरैः सह संवादे कथितं यत् अस्मिन् शिखर सम्मेलने रक्षा व्यापार निवेश ऊर्जा शिक्षा विज्ञान प्रौद्योगिकीं समेत्य विभिन्न विषयाण्यधिकृत्य चर्चा भविष्यति। रूसदेशानन्तरं प्रधानमन्त्री नरेन्द्र मोदी मंगलवासरे बुधवासरे च ऑस्ट्रेलिया देशं भविष्यति। 41 वर्षेषु कस्यचित् भारतीय प्रधानमन्त्रिणः इयं प्रथमा ऑस्ट्रेलिया यात्रा भविष्यति। भारतीय बैडमिंटन क्रीडकः प्रियांशु राजावतः एंडर्स एंटोनसेन इत्येतं कनाडा ओपन बैडमिंटन प्रतिस्पर्धायाः प्रागुपान्त्यचक्रीय क्रीडायां पराजित्य उपान्त्यचक्रीय द्वन्द्वे प्रविष्टवान्। इति वार्ताः।